यस्य कस्यापि तत्र हानिः नास्ति। भवान् आरब्धवान् वा ध्वनिमुद्रणम्? आमहम् आरब्धवान्। क्लौड् मध्ये कृतवान् न? क्लौड् मध्ये एव कृतवान्। अस्तु अस्तु। सर्वेषां संस्कृतकथाप्रेमिणाम् अत्र स्वागतं वर्तते। अहम् इदानीं प्रार्थनया वर्गस्य आरम्भं करोमि। भवन्तः सर्वे मया सह प्रार्थनां गायन्तु। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। अस्तु, पुनः एकवारं सर्वेषां स्वागतं कृत्वा अहम् आचार्यान् प्रार्थये यत् कृपया कथायाः आरम्भं करोतु इति। इदानीं गत रविवासरे वयम् आषाढभूति जम्बुक दूती कथा इति कथाम् आरब्धवन्तः। तस्य इदानीम् उत्तरार्धः अद्य। तत्र कथायाः सारांशं भवन्तः सर्वे आसन् तत्र, तथापि तत्र देवशर्मा परिव्राजकः, देवशर्मा इति कश्चन तस्य परिव्राजकः, तस्य हस्ते प्रभूतं धनं आषाढभूति नाम परवित्तापहारी तस्य समीपं शिष्यरूपेण आयाति। कुत्रचित् कार्यक्रमार्थम् आषाढभूति इति शिष्येण सह एषः देवशर्मा गच्छति। मार्गे तस्य स्नानान्तगमनकाले तस्य हस्ते यद् प्रभूतं धनमासीत् तदपि स्वीकृत्य गतवान् आसीत् सः। तद्धनं पूर्णं चौर्यं कृत्वा आषाढभूतिः पलायितः भवति। तन्मध्ये सः तत्र सः स्नानं गतवान्, शौचार्थं गतवान्। तत्र शौचकाले सः एतदपि दृष्टवान्, यदा हुडुयुद्धम् इति द्वयोः मेषयोः मध्ये युद्धं दृष्टवान्। तन्मध्ये मेषयोः घटनकाले यद् रुधिरं पतति तत् पातुं कश्चन जम्बूकः आयाति स्म। सः मनसि एवं चिन्तितवान्, अरे एतयोः मध्ये एषः जम्बूकः पतति चेत् किं भवति इति। तदेव तत्र जातं। हुडुयुद्धमध्ये मेषयोः मध्ये सः पतितः जम्बूकः तत्रैव मृतः इति तत्र प्रथमा कथा। तत्र जम्बूकस्य मरणम् इति अभवत्। आषाढभूति तु पलायनं कृत्वा गतवान्। एषः आषाढभूतिम् अन्विष्य, अयं देवशर्मा आषाढभूतिमन्विष्य तस्य पादचिह्नानि दृष्ट्वा अग्रे गतवान्। गत्वा सायंकालपर्यन्तं कस्मिंश्चित् ग्रामे सः प्राप्तवान्। तत्र ग्रामप्राप्तिसमये तत्र सः एवं दृष्टवान्, तत्र यदा सायंकालः जातः तत्र कश्चन तत्र किं तत्र एकः कुलिकः इति किं वदति, कौलिकः इति, तन्तुवायः कौलिकः इत्युच्यते। तन्तुवायः तस्य पत्न्या सह गृहतः मद्यपानार्थं निर्गच्छति स्म। तर्हि तं दृष्ट्वा एषः उक्तवान्, अहम् अतिथिः अस्मि, दूरग्रामतः आगच्छन् अस्मि, मम किञ्चित् आतिथ्यं करोतु इति। तत् श्रुत्वा कौलिकः पत्नीम् उक्तवान्, भवती एतस्य आतिथ्यं करोतु, अहं गत्वा नगरात् भवत्याः कृतेपि मद्यं स्वीकृत्य आगमिष्यामि इति सः ततः निर्गतः इति कथा। तत्र एतत् श्रुत्वा एषा बहु आनन्दिता जाता। काचित् पुंश्चली आसीत्, तस्याः कश्चन अपरः जारः आसीत्। तेन कारणेन एषः यदा निर्गतवान् तस्याः पतिः, एषा बहु आनन्देन देवशर्माणं स्वीकृत्य स्वगृहम् आगतवती। स्वगृहम् आगत्य तस्मै एकं छिद्रम् आस्तरणं तत्सर्वं दत्वा सा तत्र स्थापयित्वा देवशर्माणम् एषा शृङ्गारादिकं कृत्वा स्वं जारं देवदत्तं द्रष्टुं निर्गच्छति। तत्र
तदेव वयं गतसप्ताहे वयं तावत्पर्यन्तं वयम् आगतवन्तः। एवं तत्र किं जातम्, एवम् अभिधाय शृङ्गारविधिं विधाय यावत् देवदत्तमुद्दिश्य व्रजति, तस्मिन्नेव समये सः यदा एषा शृङ्गारादिकं कृत्वा स्वजारं द्रष्टुं यदा निर्गतवती, तदा तस्मिन्नेव समये एतस्याः पतिः सम्यक् मद्यपानं कृत्वा मदविकलाङ्गः मुक्तकेशः पदे पदे प्रस्खलन् गृहीतमद्यभाण्डः समभ्येति इति अस्ति। हस्ते पत्न्याः कृते मद्यकुम्भमपि स्वीकृत्य मुक्तकेशः प्रस्खलन् गृहीतः, सः स्खलति स्म, चलितुमपि न शक्नोति स्म मद्यपानस्य आधिक्येन। तर्हि तादृशः गृहम् आगतवान्। तस्मिन् सन्दर्भे तदा एषा एवं एतद् दृष्ट्वा, तं दृष्ट्वा सा द्रुततरं तत्र किं कृतवती, व्याघुट्य इति शब्दः आगतः। व्याघुट्य इत्युक्ते परिवर्तनं कृत्वा, तद्दिने अहम् उक्तवान् यूटर्न् इति उच्यते। व्याघुट्य स्वगृहं प्रविश्य मुक्तशृङ्गारवेष यथा पूर्वम् अभवत् इति, तावत्पर्यन्तं वयं दृष्टवन्तः, यथा पूर्वम् अभवत् इति। तदनन्तरं कौलिकः अपि तां पलायमानां तां दृष्ट्वा कृत अद्भुतशृङ्गारां विलोक्य प्रागेव कर्णपरम्परया तस्याः अपवादश्रवणात् क्षुभितहृदयः स्वाकारं निगूहमानः सदैव आस्ते इति अस्ति। सः किमस्ति, एषः अपि एतस्याः विषये किञ्चित् श्रुतवान् आसीत् पूर्वमेव। तदेव कौलिकः अपि तां पलायमानां, कौलिकः तां दृष्ट्वा तां पलाय निर्गच्छन्तीम् अलङ्कारैः भूषिताम् अद्भुतशृङ्गारा आसीत् सा, अर्थात् अत्यधिकम् अलङ्कारादिकं सा कृत अद्भुतशृङ्गारा इति, अत्यधिकशृङ्गारादिकं कृतवती आसीत् सा प्रागेव कर्णपरम्परया तस्याः अपवादश्रवणात्। अर्थात् तावता पूर्वमपि सः एतस्याः विषये, पत्न्याः विषये कर्णपरम्परया तस्याः अपवादश्रवणात् मम स्क्रीन् द्रष्टुं शक्नोति? रैट्, अस्तु अस्तु। तर्हि किञ्चित् इण्टर्नेट् समस्या जाता। अस्तु, तर्हि ततश्च तथाविधं
चेष्टितम् अवलोक्य तर्हि पूर्वमेव एषः कौलिकः एतस्य पत्न्याः विषये किञ्चित् किञ्चित् अपवादं श्रुतवान् आसीत्, परन्तु सः कदापि किमपि न उक्तवान्, सदैव निगूहमानः आस्ति। ततश्च तथाविधं चेष्टितम् अवलोक्य दृष्टप्रत्ययः क्रोधवशकः गृहं प्रविश्य तामुवाच। अर्थात् इदानीं तादृशमेव चेष्टितं दृष्ट्वा, तादृशमेव प्रवृत्तिं दृष्ट्वा अवलोक्य दृष्टप्रत्ययः, इदानीं प्रत्ययः इदानीं ज्ञानं दृष्टप्रत्ययः अर्थात् तत्र तस्य लक्षणं तत्र यत् जनैः जनानां मुखतः श्रुतवान् आसीत् कर्णपरम्परया, परन्तु इदानीं सलक्षणं तद् दृष्टम् इति दृष्टप्रत्ययः अर्थात् प्रमाणं दृष्टं तत्र दृष्टप्रत्ययः इति प्रमाणं दृष्ट्वा क्रोधवशकः सः क्रोधवशात् किं कृतवान्, गृहं प्रविश्य तामुवाच। गृहं प्रविश्य तामुवाच किम् उक्तवान्, तामेव उक्तवान्, आह पापे पुंश्चलि क्व प्रस्थितासि इति पत्नीम् उद्दिश्य स पृच्छति, भवती इदानीं कुत्र गच्छति, पापे इति तां किञ्चित् पापे इत्यादिकम् अपशब्दाः तत्र निन्दा, आ पापे पुंश्चलि क्व प्रस्थितासि, भवती कुत्र कम् उद्दिश्य कुत्र गच्छति, कुत्र गच्छन्ती अस्ति इति पृष्टवती, भवती कुत्र प्रस्थिता अस्ति। सा प्रोवाच अहं त्वत्सकाशात् आगता न कुत्रचित् अपि निर्गता। अरे अहं भवतः सकाशादेव इदानीम् आगता, अहं द्वौ मिलित्वा एव बहिर्गतौ विना त्वं तु त्वत्सकाशादेव आगता, न कुत्रचित् अपि निर्गता, अहं कुत्रापि न निर्गता अस्मि। तत्कथं मद्यपानवशात् अप्रस्तुतं वदसि इति तस्य मद्यपानस्य उपरि एषः आरोपं करोति। भवान् मद्यपानं कृतवान्, भवान् यथेष्टं पीतवान् अस्ति, तेन कारणेन अप्रस्तुतं वदसि, त्वम् अप्रस्तुतं वदसि इति। असम्बद्धम्, अप्रस्तुतम् इत्युक्ते असम्बद्धम् इत्यर्थः। त्वम् असम्बद्धं कथयति, अर्थात् परस्परसम्बन्धः एव नास्ति इति। अथवा साधु च इदम् उच्यते, सापि एकमते अथवा एवमेव साधु उच्यते। किं साधु उच्यते, तत्र एवमस्ति, मद्यपानिनः किं कुर्वन्ति, मद्यपानिनः किं किं कुर्वन्ति, यदि सम्यक् सुरापानं भवति ते एतदेव कुर्वन्ति, किं वैकल्यं धरणीपातम् अयथोचितजल्पनं सन्निपातस्य चिह्नानि मद्यं सर्वाणि दर्शयेत्। एतत् सर्वत्र द्रष्टुं वयं शक्नुमः। वैकल्यं शरीरे विकलता द्रष्टुं शक्नोति, कथञ्चित् चलति। धरणीपातम् इत्युक्ते सर्वदा भूमौ पतनम्, उत्तिष्ठति पतति, उत्तिष्ठति पतति। अयथोचितजल्पनम् अनुचितं जल्पनम्, अनुचितं बडबड किमपि जल्पनं करोति। सन्निपातस्य चिह्नानि, सन्निपातज्वरः अस्ति, कम्पनम् इत्यादिकं, सन्निपातज्वरः इति ज्वरः, फीवर्, तत्र कम्पनं भवति, बहु कम्पनं भवति, तर्हि तादृशकम्पमानः भवति एषः। सन्निपातज्वरस्य यानि चिह्नानि भवन्ति मद्यं सर्वाणि दर्शयेत् इति, अर्थात् तानि सर्वाणि अपि मद्यं दर्शयति इत्युक्ते मद्यं यः पीतवान् सः तथा करोति इत्यर्थः, सः तथा करोति इत्यर्थः। इतोपि अस्ति तत्र वैकल्यं धरणीपातम् अयथोचितजल्पनं सन्निपातस्य चिह्नानि मद्यं सर्वाणि दर्शयेत्। करस्पन्दो अम्बरत्यागः तेजोहानि सरागता वारणी संगजावस्था भानुनाप्यनुभूयते इति। तत्र सूर्येण सह मद्यपस्य किं करोति, किञ्चित् उपमानमपि दर्शयति तत्र एषः विष्णुशर्मा। कथं वदति, करस्पन्दः, तत्र यः मद्यं सम्यक् पिबति तस्य हस्तयोः किं भवति, इतस्ततः सञ्चालनम्, अर्थात् अनावश्यकं करस्पन्दः। अम्बरत्यागः, एतत् किञ्चित् हैक् अस्ति, अम्बरत्यागः वस्त्रत्यागः, वस्त्राणां पुनः आवश्यकता न भवति। अम्बरत्यागः, तेजोहानिः, तेजसः हानिः, मुखे तेजः न भवति। सरागता, रागवशत्वं, सरागता दृश्यते, पुनः रागवशत्वं दृश्यते, अर्थात् पुनः मुखे वर्णभेदः इत्यादिकं।
सरागः भवति, नेत्रयोः अपि वर्णभेदः भवति, तद् सर्वं भवति। वारणी संगजावस्था, वारुणी अस्ति, वारुणी संगजावस्था, वारुणी इत्युक्ते मध्यम, मध्यम इत्यर्थः। वारुणी इति मध्यम इति एकः अर्थः। वारुणी इति तत्र पश्चिमदिशा इत्यपि अर्थः अस्ति। वारुणी इति पश्चिमदिशा इत्यपि अर्थः अस्ति वारुणी शब्दस्य। तर्हि तत्र उभयदापि अस्ति, तत्र भानुनापि अनुभूयते। वारुणी संगजावस्था इत्युक्ते मध्येन सह संगः भवति चेत् एषा अवस्था भवत्येव। भानोः अपि एवं, भानुनापि अनुभूयते इति, सूर्योऽपि अनुभूयते एवमिति। सूर्यस्य मद्यपानेन न, सूर्यस्य मद्यपानेन न, तत्र अर्थान्तरः स्वीकरणीयः। सूर्यः वारुणी संगः नाम अस्तमनकाले सूर्यस्यापि एवं भवति। वारुणी इति पश्चिमदिक्, तर्हि पश्चिमदिक् संगकाले, पश्चिमदिशि यदा सूर्यः गच्छति अस्तमनकाले करस्पन्दः भवति सूर्यस्यापि। सूर्यस्य करः नाम किरणं, सूर्यस्य किरणानां न्यूनता भवति तत्र। वारुण्याः संगं करोति तदा किरणानां ह्रासः भवति, तदेव करस्पन्दः। मद्यपानां तु करचालनम्। अम्बरत्यागः, सूर्यः आकाशं त्यजति, समुद्रं प्रविशति, मद्यपः अम्बरत्यागं करोति, वस्त्रत्यागं करोति इति उभयत्रापि अर्थभेदः। तेजोहानिः, अस्तमनकाले सूर्यस्य तेजसः हानिः भवति। सरागता, तत्र वर्णभेदः भवति। तर्हि वारुणी संगजावस्था भानुनापि अनुभूयते इति उक्तं। केवलं मद्यपस्य नास्ति, परन्तु अत्र वारुणी इत्यस्य मद्यम् इति एकः अर्थः, अपरः अर्थः पश्चिमदिक् इति अपरः अर्थः इति अर्थद्वयं तत्र अस्ति। तत्र मद्यपविषये भिन्नः अर्थः, सूर्यविषये भिन्नः अर्थः इति स्वीकरणीयम्। अस्तु, तदनन्तरं सोऽपि तत् श्रुत्वा, इदानीं पत्नी एतस्य मद्यपानदोषम् इति कथयति। तर्हि सः वदति, सोऽपि तत् श्रुत्वा प्रतिकूलवचनं वेषविपर्ययं च अवलोक्य तामाह। अरे, सा इदानीं विपरीतं वदति, तस्य प्रत्युत्तरं ददाति, प्रतिकूलं वचनं ददाति। अनन्तरं तस्याः वेषविपर्ययमपि सः दृष्टवान्। वेषविपर्ययं नाम सा इदानीं भिन्नं वेषं कृतवती अस्ति, भिन्नवेषं धृतवती अस्ति। तत्सर्वं दृष्ट्वा एतत् श्रुत्वा च तामाह। पुंश्चली, पुंश्चली इति वस्तुतः संस्कृतभाषायां पुंश्चली इति वस्तुतः निन्दावाचकशब्दः। पुंश्चली इति निन्दावाचकशब्दः। पुंश्चली किं वदामः, अत्यन्त निन्दावाचकः शब्दः अस्ति पुंश्चली। चिरकालं श्रुतो मया, पुंश्चली चिरकालं श्रुतो मया तव अवपादः। अरे, बहुवर्षेभ्यः, बहुकालतः अहं भवत्याः विषये एतत् शृण्वन् अस्मि। तदद्य स्वयं सञ्जातप्रत्ययः तव यथोचितं निग्रहं करोमि इति सः उक्तवान्। सः वदति, सः किं वदति, अरे, बहु समयतः अहम् एतत् शृण्वन् अस्मि, अद्य तु अहं सर्वं सलक्षणं दृष्टवान्, सप्रमाणं दृष्टवान्। तर्हि इदानीम् अहं भवत्यै अद्य यथोचितं निग्रहं करोमि इति सः एवम् उक्तवान्। अर्थात् इदानीं किं करिष्यामि अहम्, इदानीम् अद्य भवत्याः विषये इदानीं मम एवं दण्डयामि इति, तदेव सः उक्तवान्। अर्थात् निग्रहं करोमि इति अभिधाय उक्त्वा लगुटप्रहारैः, लगुटं नाम काष्ठं तत् स्वीकृत्य तस्य दण्डेन, लगुडेन, दण्डेन सम्यक् ताडितवान् एषः। तदेव लगुटप्रहारैः तां जर्जरितदेहां कृत्वा, जर्जरितं जातं। जर्जरितम् इत्युक्ते तस्याः शरीरस्य इतस्ततः मारणेन सा वस्तुतः अत्यन्त कष्टतां वेदना दुर्बला जाता। सा जर्जरितदेहाम् इति उच्यते। तत्र जर्जरितत्वं नाम एवमस्ति, तद् किं वदामि, बहु अत्यन्ताधिकताडनेन या अवस्था भवति शरीरे, सा अवस्था एव जर्जरितावस्था इत्युच्यते। तद् जर्जरितं जातम्, अर्थात् इदानीं किमपि कर्तुमेव न शक्नोति, तादृशं कष्टं जातं तस्याः। सा विधाय स्थूणया सह, अर्थात् तत्र एकः स्तम्भः आसीत्, तेन स्तम्भेन सह दृढबन्धनेन बद्ध्वा सोऽपि मतविह्वलाङ्कः निद्रावशम् अगमत्। अरे, सम्यक् ताडितवान् एषः। सा बहु दुर्पीडिता जाता। सा इदानीं ताम् एकः स्तम्भः तत्र आसीत्, तत्र एकं रज्जुम् उपयुज्य
तां तत्र बन्धनं कृत्वा एषः मदविकलाङ्गः, अरे एषः तु सम्यक् उन्मत्तः अस्ति, पीत्वा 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 सः अपि किमपि किमपि एतत् सर्वं कृत्वा मदविकलाङ्गः, मदेन विकलाङ्गः, दुर्बलाङ्गः अर्थात् स्खलिताङ्गः निद्रावशम् अगमत्। सोऽपि तत्र निद्रां कृतवान्। एतत् सर्वं देवशर्मा तत्र पश्यति इति भवन्तः स्मरन्तु। देवशर्मा तस्मिन् गृहे अस्ति अस्माकं। देवशर्मा एतत् सर्वं पश्यन् अस्ति। अत्रान्तरे तस्याः सखी नापिती कौलिकं निद्रावशगतं विज्ञाय तां गत्वा इदमाह। इदानीं कथायाः तृतीयं पात्रम्। अस्माकं कथायाम् आषाढभूति अस्ति, जम्पुकः अस्ति, नापिती अस्ति। तर्हि एषा नापिती तत्र आगता। नापिती इति नापितस्य पत्नी। नापितः इत्युक्ते क्षुरकः, यः केशकर्तनादिकं करोति सः नापितः। तस्य पत्नी नापिती तत्र आगता। काचित् एतस्याः सखी अस्ति, कौलिकपत्न्याः सखी। सा तृतीया सा अस्ति। तस्याः किं भवति वृत्तम् इति अग्रे कथयति। अत्रान्तरे तस्याः सखी नापिती कौलिकं निद्रावशकतं विज्ञाय, इदानीं कौलिकः सम्यक् निद्रां कृतवान् इति ज्ञात्वा तां गत्वा इदमाह। तत्र तस्याः समीपं गत्वा एतत् उक्तवती। सा एतस्याः सखी अस्ति। अरे सखी, स देवदत्तः तस्मिन् स्थाने त्वां प्रतीक्षते। सखी, स देवदत्तः अर्थात् एतस्याः जारः, तस्याः कामुकः तत्र तिष्ठति इति तस्य नाम देवदत्तः। सखी, स देवदत्तः तस्मिन् स्थाने त्वां प्रतीक्षते, अर्थात् भवतीं प्रतीक्ष्य सः तत्र तिष्ठति। तत् शीघ्रम् आगम्यताम्। अरे भवती शीघ्रं तत्र आगच्छतु इति एषा वदति। सा च एषा कौलिकपत्नी वदति। कौलिकपत्नी उक्तवती, पश्य मम अवस्थाम्। अरे मम अवस्थां पश्यतु इदानीं, मम कीदृशी अवस्था अस्ति इदानीं। तत्र इदानीम् अहं तु, स वदति, पश्यतु पश्य मम अवस्थां, तत् कथं गच्छामि। अरे अहं कथं गच्छामि इदानीम्, अहम् इदानीं बन्धिता अस्मि अत्र, तत् कथं गच्छामि। तत् श्रुत्वा तत् गत्वा ब्रूहि तं कामिनं यदस्यां रात्रौ न त्वया सह समागमः इति। तर्हि सखी, भवती एवं करोतु, तत्र गत्वा तं वदतु मम अवस्था एषा अस्ति, तत् कथं गच्छामि अहं, तत् गत्वा ब्रूहि तं कामिनम्, अर्थात् यः तस्याः कामुकः देवदत्तः, तं वदतु इदानीम् अहम् आगन्तुं न शक्नोमि, यदस्यां रात्रौ न त्वया सह समागमः इति। अर्थात् अद्य भवता सह मम समागमः न भवति इति तं सूचयतु इति उक्तवती सा। तर्हि नापिति प्राह, सखी मामैवं वद। नापिति तत्र अग्रे वदति, नापिति प्राह, सखी मामैवं वद, नायं कुलडा धर्मः। तर्हि नापिति कौलकपत्नीम् उद्दिश्य वदति, अरे एष कुलडा धर्मः नास्ति। अर्थात् भवती अत्र कुलडा धर्मः इति यः पति अस्ति तथापि अन्यं पुरुषं या इच्छति स कुलडा इति अस्ति। अत्र बहु किं वदामः, निन्दार्थकशब्दः नास्ति। तेन कारणेन सा ताम् उद्दिश्य वदति एष कुलडा धर्मः नास्ति इति। यदि सा तु बहु निन्दावाचकशब्दः चेत् एवं पुरतः वक्तुं न शक्नोति। सा सखी अस्ति खलु, तेन मामैवं वद नायं कुलडा धर्मः इति। कुलडा धर्मः, एतत् कुलडा धर्मः नास्ति, भवत्या गन्तव्यमेव अस्ति। उक्तं च तत्र अहम् एकं श्लोकं वदामि, समानार्थकम् अथवा समानविषयः एव भवति चेत् तादृशश्लोकान् अहं किञ्चित् स्किप् करोमि, भवन्तः अनन्तरं पठितुमपि शक्नुवन्ति। उक्तं च किमस्ति, विषमस्थस्वादुफलग्रहण व्यवसाय निश्चयो येषाम् उष्ट्राणामिव तेषां मन्येऽहं शंसितं जन्म। विषमस्थ स्वादुफल ग्रहण व्यवसाय निश्चयः येषाम् उष्ट्राणामिव, अर्थात् यदा उपरि विषमस्थाने स्थितस्य स्वादुफलग्रहणम् अर्थात् मधुरफलस्य ग्रहणाय व्यवसाय निश्चयः अर्थात् ये कृतनिश्चयाः भवन्ति येषाम् उष्ट्राणामिव। यदा उष्ट्राः सन्ति ते वृक्षस्य उपरि मधुरफलानि सन्ति चेत् महता प्रयत्नेन कथञ्चित् तद् खादितुं ते प्रयत्नं कुर्वन्ति।
कथञ्चित् स्वीकुर्वन्ति एव यदि महता प्रयत्नेन। तद्वत् तद्वत् किमस्ति, उष्ट्राणामिव तेषां मन्ये अहं शंसितं जन्म। एवमेव तत्र एवमेव एताः कुलटाः अपि एवमेवम् अस्ति। ते अपि दुर्लभमपि ते तत्र तत् प्राप्तुं प्रयत्नं कुर्वन्ति इति। उष्ट्राणामिव तेषाम् उष्ट्राणामिव मन्ये अहं शंसितं जन्म इति। अर्थात् एतासां जन्म एवमेवं शंसितं प्रशस्यते। कथं प्रशस्यते? यथा उष्ट्रः महता कष्टेनापि तद् फलं प्राप्नोति, तद्वत् परपुरुषसमागमं प्राप्नुवन्ति कुलटाः इति। कथञ्चिदपि परपुरुषसङ्गमं प्राप्नुवन्ति इति। तत्र एवमस्ति। इत्युक्ते ताः कुलटाः कथमपि परपुरुषसङ्गमार्थं निर्गच्छन्ति एव इति। तस्मिन्नेव अर्थे अग्रिमः श्लोकः अपि अस्ति इति कृत्वा अहम् एतत् त्यक्त्वा अग्रे गच्छामि। तत्र इदानीं स अब्रवीत्, अर्थात् इदानीं श्लोकद्वयम् अहं स्किप् करोमि। तत्र समानार्थः अधिकभेदः नास्ति। अर्थात् कुलटाः कथमपि परपुरुषसङ्गमार्थं गच्छन्ति इति तस्य आशयः। स अब्रवीत् यद्येवं तर्हि कथया, कथं दृढबन्धनैः यद्वा सति तत्र गच्छामि। इदानीं सा नापितीं पृच्छि कौलकपत्नी पृच्छति, अरे अस्तु भवती यदुक्तवती तत् सत्यं, यद्येवं तर्हि कथया, भवती कथयतु कथं दृढबन्धनैः यद्वा, कथं दृढबन्धनैः बद्धा सती तत्र गच्छामि। अरे इदानीम् अहं दृढबन्धना एवं दृढबन्धना बन्धिता अस्ति, तर्हि बद्धा अस्ति दृढबन्धनैः रज्जुभिः सति, तत्र कथम् अहं गच्छामि। सन्निहितश्च अयं पापात्मा मत्पतिः। एषः वदति, अरे एषः मत्पतिः पापात्मा दुष्टः इदानीं गृहमपि प्राप्तवान् अस्ति, सन्निहितश्च अयं पापात्मा मत्पतिः, तर्हि अहं कथं गच्छामि। इदानीम् अहं किं कर्तुं शक्नोमि। नापिति आह सखी मदविह्वलोऽयं सूर्यकरस्पृष्टः प्रबोधं यास्यति। पश्यतु, सः वदति, सखी वदति, मदविह्वलः एषः सम्यक् उन्मत्तः, एतस्य इदानीं सम्यक् नशा अस्ति, सम्यक् पीतवान् अस्ति, तर्हि मदविह्वलः सः। अयं सूर्यकरस्पृष्टः प्रबोधं यास्यति। सूर्यकरस्पृष्टः इत्युक्ते यावत् सूर्यकिरणाः तस्य शरीरे पतन्ति तदेव सः उत्तिष्ठति, तन्मध्ये तस्य उत्थानं तु न भवति। निश्चयेन तदहं ताम् उन्मोचयामि। अरे अहं भवतीम् उन्मोचयामि, अहं भवतीम् इतः, एषः मत्तः अस्ति, प्रातःकाले सूर्यस्य किरणाः यदा भवति तदेव सः उत्थितः भवति, भवतीं बन्धनात् अहं विमोचयामि। माम् आत्मस्थाने बद्ध्वा द्रुततरं देवदत्तं सम्भाव्य आगच्छ इति वदति। अरे एषः एवं वदति, किं वदति, भवत्याः स्थाने मम बन्धनं करोतु, अनन्तरं भवती तत्र गत्वा देवदत्तेन सह सम्भाव्य, देवदत्तेन सह मिलित्वा किं देवदत्तं सन्तोष्य प्रत्यायातु इति वदति। एषः उपायं वदति, आगच्छ। सा अब्रवीत् एवमस्तु इति। अर्थात् कौलिकपत्नी उक्तवती भवतु, एवं भवतु इति उक्तवती। तदनु सा नापिति तां स्वसखीं बन्धनाद् विमोच्य तस्याः स्थाने यथा पूर्वम् आत्मानं बद्ध्वा तां देवदत्तसकाशे संकेतस्थानं प्रेषितवती। किं जातं, तदनु सा नापिति, तदनुसारं सा नापिति किं कृतवती, तां स्वसखीं बन्धनाद् विमोच्य, अरे एकनिमेषः, अस्तु। तर्हि तत्र एषः वदति किं इति, स्वस्थाने तां बद्ध्वा इदानीम् एषा गतवती,
कौलिकः कस्मिंश्चित् क्षणे समुत्थाय किञ्चित् गतकोपः विमतः तामाह। तत्र एव उक्ति। तर्हि एषः किञ्चित् स गतवती खलु, तर्हि नापीति गतवती। कौलिकः कस्मिंश्चित् क्षणे समुत्थाय किञ्चित् गतकोपः विमतः तामाह। अर्थात् किं जातं, किञ्चित् एतस्य किञ्चित् कौलिकस्य प्रबोधः जातः, अर्थात् किञ्चित् किञ्चित् मद्यम् अतः गतं। तर्हि एषः तत्र उत्थाय गतकोपः, किञ्चित् कोपः अपि किञ्चित् न्यूनः जातः। तर्हि एवं तस्मिन् समये सा एवं तत् कोपः किञ्चित् शान्तः आसीत्। सः मदिरायाः मदः अपि किञ्चित् न्यूनः जातः तत्र। तेन कारणेन सः विमतः अस्ति, किञ्चित् विगतः मतः, अर्थात् मतः किञ्चित् न्यूनः जातः। तामाह हे परुषवादिनी, हे परुषवादिनी, अर्थात् किं वदति, हे परुषवादिनी इति वदति, अर्थात् रूक्षं वदति इति परुषवादिनी, रूक्षभाषिणी इति। यदद्य प्रभृति गृहात् निष्क्रमणं न करोषि न च परुषं वदसि ततः त्वाम् उन्मोचयामि इति वदति। इदानीं चिन्तयतु, नापीति अस्ति तत्र, तस्य पत्नी तु गता अस्ति। तर्हि एषः ताम् उद्दिश्य वदति, पत्नीम् उद्दिश्य इति सः न जानाति खलु। तर्हि यदद्य प्रभृति गृहात् निष्क्रमणं न करोषि, अद्य आरभ्य भवती गृहतः न बहिर्गच्छति चेत्, न च परुषं वसति, यदि न रूक्षं न वदति चेत्, किं यदा एवं न करोति चेत् ततः त्वाम् उन्मोचयामि। यदि एवम् अस्ति चेत् अहं भवतीं, यदि भवती रूक्षतया न वदति, अनन्तरं यदि भवती गृहात् न निर्गच्छति बहिः, यदि एवं चेत् त्वां बन्धनात् मोचयामि इति सा वदति। नापीत्यपि स्वरभेदभयात्, इदानीम् अत्र गौलिकपत्नी तु नास्ति, नापीति अस्ति। तर्हि नापीति वदति चेत् एषः अवगच्छति, ध्वनिः भिन्ना भवति। तेन कारणेन नापीत्यपि स्वरभेदभयात्, स्वरभेदः भवति इति भयेन किं भवति, स्वरभेदभयात् यावत् न किञ्चित् ऊचे, अर्थात् सा किमपि न उक्तवती, न किञ्चित् ऊचे, तावत् सोऽपि भूयः भूयः तां तदेव आह। एषः वारं वारं ताम् एतदेव पृच्छति स्म। एतस्याः तु कण्ठस्वरभेदभयेन एषा किमपि न वदति। अथ सा यावत् प्रत्युत्तरं किमपि न ददी, यदि यावत् पर्यन्तं प्रत्युत्तरं न ददौ तावत् सः कुपितः किं कृतवान्, सः कुपितः तीक्ष्णशस्त्रम् आदाय तस्याः नासिकाम् अच्छिनत्। अतः महान् कोपः जातः। एष एतावत् पर्यन्तं किमपि उत्तरमेव न वदति। तर्हि तस्य कोपेन सः किं कृतवान्, तस्य कोपः अभवत्, किमपि न ददौ, न प्रत्युत्तरं किमपि न ददौ, स न प्रत्युत्तरं दत्तवती। तावत् सः प्रकुपितः किं कृतवान्, तीक्ष्णशस्त्रम् आहूय, तीक्ष्णं शस्त्रं गृहीत्वा किं कृतवान्, तस्याः नासिकाम् अच्छिनत् इति। तस्याः नासिकां तु किं कृतवान्, सः कर्तितवान्, छेदनं कृतवान् इत्यर्थः। आह च रे पुंसलि तिष्ठ इदानीं, न त्वां भूयः तोषयिष्यामि, इतः परम् अहं भवतीं कदापि मधुरवचनैः अहं भवतीं न तोषयिष्यामि इति जल्पन् पुनरपि निद्रावशम् अगमत्। सः मध्ये उत्थितः, एतावत् उत्तमकार्याणि कृत्वा पुनः सः पुनरपि निद्रां प्रति गतवान्। अर्थात् तस्याः नासिकाच्छेदं कृत्वा सः पुनरपि निद्रावशम् अगमत्, निद्रां प्राप्तवान्। देवशर्मापि किं भवति, देवशर्मा यदा सर्वं पश्यन् अस्ति, तत्र देवशर्मणः भाग्यमेतत्, तस्य धनं तु गतमेव। देवशर्मापि वित्तनाशात् क्षुक्षामकण्ठः नष्टनिद्रः तत्सर्वं स्त्रीचरित्रम् अपश्यत्। तत्र स्त्रीणाम् एतत् सर्वं चरित्रं सः तत्र दृष्टवान्। स्त्रियः एतत् सर्वं सः किमर्थं, वित्तनाशात्, धनं तु नष्टमस्ति तस्य, क्षुक्षामकण्ठः, स क्षुधा अस्ति, तस्य किमपि न प्राप्तवान्, तस्य खादितुं किमपि, सः बुभुक्षितः अपि अस्ति, नष्टनिद्रः, निद्रापि नष्टः आसीत्, तस्य तत्सर्वं स्त्रीचरित्रम् अपश्यत्। सापि कौलिकभार्या यथेच्छया देवदत्तेन सह सुरतसुखम् अनुभूय कस्मिंश्चित् क्षणे
स्वगृहम् आगत्य तां नापितीम् इदमाह। पश्यतु किं वदति सा। इदानीं सा तत्र गतवती कौलिकभार्या यथेच्छया देवदत्तेन सह सुरतसुखम् अनुभूय देवदत्तेन सह सा समागमं कृत्वा सुखम् अनुभूय कस्मिंश्चित् क्षणे यदा रात्रेः कस्मिंश्चित् काले स्वगृहम् आगत्य इदानीं स्वगृहं पुनः आगतवती। स्वगृहम् आगत्य किं कृतवती तां नापितीम् इदमाह। तत्र नापिती अस्ति, नापितीं प्रति इदमाह। अयि शिवं भवत्याः, अरे भवत्याः सुखमस्ति खलु, कापि समस्या नास्ति खलु इति पृष्टवती सा। तर्हि नायं पापात्मा मम गतायाम् उत्थितः नासीत् वा? अर्थात् एवं पृच्छति, भवती सम्यक् अस्ति खलु, नायं पापात्मा मम गतायाम् उत्थितः आसीत्, अर्थात् एषः मम पतिः पापात्मा दुष्टः, यदा अहं गतवती तदा न उत्थितः खलु। नापितीत्याह, नापित्याह, नापिति उक्तवती। नापिती किम् उक्तवती? शिवं नासिकया विना शेषस्य शरीरस्य। अरे सुखमस्ति, सर्वं सुखमस्ति, नासिकां विहाय शरीरस्य अन्यस्य सर्वस्य सुखमस्ति, नासिका तु कर्तिता अस्ति। शिवं नासिकया विना शेषस्य शरीरस्य, न शिवं नासिकया विना शेषस्य शरीरस्य शिवं मङ्गलमस्ति, नासिकायाः तु गतमेव। तद्रुतं मां मोचय, बन्धनाद् यावन्नायं मां पश्यति येन स्वगृहं गच्छामि। अरे शीघ्रातिशीघ्रं मां मोचय, तद्रुतं मां मोचय, बन्धनात् यावन्नायं मां पश्यति, अर्थात् यावत्पर्यन्तम् एषः मां न पश्यति येन स्वगृहं गच्छामि, अहं शीघ्रातिशीघ्रं मम गृहं गच्छामि इति। तर्हि मां मोचय इति सा उक्तवती। अन्यथा भूयोप्येष दुष्टतरः कर्णच्छेदादि निग्रहं करिष्यति। अरे अन्यथा एष वराकः पुनरपि उत्तिष्ठति चेत् इदानीं नासिका एव छिन्ना जाता, इदानीं एष कर्णच्छेदोऽपि करिष्यति। ततः पूर्वं मां कथञ्चित् भवति इतः शीघ्रं मां निष्कासयतु इति मोचयतु इति सा उक्तवती। तथा अनुष्ठिते भूयोऽपि कौलिकः उत्थाय तामाह। अर्थात् एतत् सर्वं तत्र प्रवृत्तम्। इदानीं नापिती निर्गता, तत्र नापिती निर्गता, तदनन्तरं पुनः किमस्ति, एषा तत्र बन्धिता अस्ति। इदानीं कौलिकपत्नी तस्मिन् स्थाने पुनरायाता, एषा तु गता अस्ति। तर्हि तथा अनुष्ठिते भूयोऽपि कौलिकः उत्थाय तामाह। पुनरपि सः उत्थितवान्। कः? कौलिकः उत्थितवान्। कौलिकः उत्थाय तामाह। किमाह? अरे पुंशली, किम् अद्यापि न वदसि? अरे भवती इदानीं पर्यन्तमपि किमपि न वदति? इदानीमपि किमपि न वदति भवती? पूर्वं पृष्टवान्, इदानीमपि किमपि न वदति वा? किं भूयः अपि अतः दुष्टतरं निग्रहं कर्णच्छेदेन करोमि? अरे इदानीं नासिका छिन्ना जाता भवत्याः, अहं छेदनं कृतं। इदानीं किमस्ति? इदानीं भवत्याः कर्णमपि अहं छेदनं करोमि वा? कर्णच्छेदेन करोमि वा? भवत्याः इतोपि दुष्टतरं करिष्यामि वा इति तत्र एवम् उक्तवान्। अर्थात् किमर्थम् इदानीमपि प्रश्नस्य उत्तरं न वदति? कर्णच्छेदेन इतोपि अधिकं दण्डयामि वा इति सः पृष्टवान्। तर्हि एषा किम्? एषा बुद्धिमती, एषा किं करोति इति पश्यतु। एषा बुद्धिमती सा किं वदति? एषा बहु कोपेन वदति, अथ सा सकोपं सा अधिक्षेपम् इदमाह। सा पतिमुद्दिश्य महता कोपेन तस्याः महान् कोपः जातः, सा महता कोपेन अधिक्षेपम् इदम् आह। अर्थात् बहु कोपेन पतिं निन्दति एवम् अभवत्। किं? धिङ् धिक् मूर्ख, धिङ् धिक् महामूढ, अरे रे रे मूर्ख, रे रे मूर्ख महामूढ, को मां महासतीं दर्शयितुं व्यङ्गयितुं वा सः? भवान् किं महासतीं दर्शयितुं व्यङ्गयितुं वा समर्थः? अर्थात् अहं बहु सती अस्मि, सती इत्युक्ते उत्तमा पत्नी अस्मि, धर्मपत्नी अस्मि, मां भवान् महासतीम्, अर्थात् महासती इति एवं वदति, महापतिव्रताम् इत्यर्थः। महापतिव्रताम्, अहं महापतिव्रता अस्मि, महासतीं मां पीडयितुं, महासतीं दर्शयितुं, पीडयितुं, व्यङ्गयितुं, व्यङ्गयितुं नाम विकलाङ्गतां कर्तुं, नासिकाच्छेदेन कर्णच्छेदेन इत्यादि व्यङ्गयितुं वा समर्थः भवान्? तच्छृण्वन्तु सर्वेऽपि लोकपालाः। सा तत्र बहु नाटकं करोति। इदानीं
सा वदति सर्वे लोकपालाः यदा मम मम मया कथ्यमानम् इदं वचनं शृण्वन्तु। तत्र किं वदति एषा पश्यतु। आदित्यचन्द्रावनिलोनलश्च द्यौर्भूमिरापो हृदयं यमश्च अहश्च रात्रिश्च उभे च सन्ध्ये धर्मश्च जानाति नरस्य वृत्तम् इति वदति। अरे नरस्य वृत्तम् एते सर्वे जानन्ति। के आदित्यः सूर्यः, चन्द्रः, वायुः अनिलः, अनलः अग्निः, द्यौः आकाशः, भूमिः जलम् आपः, हृदयं यमः, अहः, रात्रिः। एते सर्वे दिनं रात्रि द्वौ सन्ध्याकालौ एतत् सर्वम् अनन्तरं द्वौ सन्ध्याकालौ धर्मः एतत् सर्वम् एते सर्वे एते धर्मश्च किं नरस्य वृत्तं जानाति, नरस्य चरित्रं जानाति इति स वदति। तद् यदि मम सतीत्वम् अस्ति मनसापि परपुरुषः न अभिलषितः ततः देय भूयोपि मे नासिकां तादृग्रूपाम् अक्षतां कुर्वन्तु इति वदति सा। अर्थात् एतस्याः बुद्धिं पश्यतु। एषा किं वदति, एतस्याः नासिका तु छिन्ना नास्ति, नासिका तु गदा नापित्याः, नापिती तु गतवती अस्ति। एषा तत्र आगत्य स्थितवती। इदानीं एतान् सर्वान् आहूय वदति तद्यदि मम सतीत्वम् अस्ति, मम पातिवृत्यमिति सम्यक् अस्ति, मनसापि परपुरुषः नाभिलषितः, परपुरुषस्य विषये मम अहं मनसापि न इष्टवती इति तदि अस्ति, तदो देव भूयोपि मे नासिकाम्, अर्थात् इदानीम् एषः मम नासिकां कर्तितवान्, तर्हि भूयोपि मे नासिकां रूपाम् अक्षतां कुर्वन्तु इति। अर्थात् पूर्वं यदा आसीत् तादृश अक्षतां कुर्वन्तु इति एषा तत्र एताः देवताः उद्दिश्य स वदति। तद्यदि मम सतीत्वमस्ति मनसापि परपुरुषः नाभिलषितः ततो देवा भूयोपि मे नासिकां तादृग्रूपां कुर्वन्तु, पूर्वं यदा आसीत् तथा कुर्वन्तु, अनन्तरं किम् अक्षतां कुर्वन्तु, यदा क्षतिरहितां कुर्वन्तु इति वदति। अक्षतां कुर्वन्तु, तत्र क्षतिरहितां कुर्वन्तु, तादृशीमेव तत्र कुर्वन्तु इति वदति। मम पुनरपि क्षतरहितां कुर्वन्तु इति वदति। तत् क्षतरहितमेव अस्ति, तत्र तस्याः नासिका तु क्षतरहिता एव अस्ति। अथवा पुनः वदति, इतोपि वदति सा, कारण तस्याः बहु विश्वासः अस्ति खलु, तस्याः किमपि न जातम्। अथवा यदि मम चित्ते परपुरुषस्य भ्रान्तिः अपि भवति तदा मां भस्मसात् नयन्तु इति वदति सा। अर्थात् यदि मम मनसि चित्ते परपुरुषस्य भ्रान्तिः अपि भवति, अर्थात् यदि मम मनसि परपुरुषस्य भ्रान्तिः वा भवति तदा मां भस्मीकुर्वन्तु इति देवान् उद्दिश्य सा प्रार्थनां करोति, एतत् करोति। एवम् उक्त्वा भूयोऽपि तमाह। एतदनन्तरं पतिमुद्दिश्य सा एवम् उक्तवती, भो दुरात्मन् पश्य मे सतीत्वप्रभावेण तादृश्येव नासिका संवृत्ता इति वदति सा। अयि पश्यतु भवान्, इदानीं मम सतीत्वं पश्यतु, मम पूर्वं यथा नासिका आसीत् इदानीं तादृशी नासिका पुनः संवृत्ता अस्ति, भवान् उत्थाय मां पश्यतु इति सा पतिमुद्दिश्य वदति। पश्यतु, तदेव भो दुरात्मन् पश्य मे सतीत्वप्रभावेण तादृश्येव नासिका संवृत्ता, पूर्वं यदा आसीत्, पूर्वं यादृशी नासिका आसीत् तादृशी एव संवृत्ता इति वदति। अथ असौ उल्मुखमादाय यावत् पश्यति तावत् तद्रूपां नासिकां च भूतले रक्तप्रवाहं च महान्तम् अपश्यत्। सः किं कृतवान्? सः तत्र बहिर्वा महानसे वा गत्वा उल्मुखम् आदाय उल्मुखं नाम एवं वदति। उल्मुखो नाम किमस्ति? उल्मुखं नाम दग्धकाष्ठं। यदा वयम् अर्धदग्धकाष्ठं भवति खलु, यदा चुल्लिका भवति गृहे, चुल्लिकायां काष्ठं स्थापयति, तत् काष्ठं यदा ज्वलति तस्य अर्धभागः, यदा उल्मुखं नाम अर्धदग्ध काष्ठम् इत्यर्थः, तद् उल्मुखं।
तद् उल्मुखमानीय आदाय सः गत्वा चुल्लिकातः महानसाद् वा बहिर्वा कुत्रचित् ततः उल्मुखम् आनीय आदाय यावत् पश्यति तावत् तद्रूपां नासिकां च भूतले रक्तप्रवाहं च महान्तम् अपश्यत्। अरे सः दृष्टवान् तथा पत्न्याः नासिका तु तत्रैव अस्ति, तत्र किमपि न जातमस्ति, परन्तु अधः पश्यामः चेत् अधः भूतले तु रक्तप्रवाहं च महान्तं रक्तप्रवाहं च अपश्यत्। तस्य विश्वासः जातः। इदानीं भूतले रक्तप्रवाहः तस्याः नासिका पूर्ववती। तर्हि सः चिन्तितवान्, अरे भगवताम् अनुग्रहेण एषा तु पतिव्रता एव अस्ति, पश्यतु पुनः तस्याः नासिका आगता यथा पूर्वम् अभवत् इति एषः कौलिकः चिन्तयति। अथ स विस्मितमनाः तां बन्धनात् विमुच्य शय्यायाम् आरोप्य च चाटुशतैः पर्यतोषयत्। तस्य बहु दुःखम् अभवत्। सः विस्मितः जातः, विस्मितमनाः अर्थात् तस्य एवमस्ति, नितरां विस्मितः सः। पत्नी निश्चयेन पतिव्रता इति सः तस्य विश्वासः जातः। तां बन्धनात् विमुच्य, बन्धनात् तां स्वीकृत्य, तदनन्तरं पुनः विस्मितमनाः तां बन्धनात् विमुच्य शय्यायाम् आरोप्य, तस्याः पर्यङ्कपर्यन्तं नीत्वा शय्यायाम् आरोप्य च चाटुशतैः पर्यतोषयत्। चाटुशतैः चाडुक्तिभिः अर्थात् मधुरवचनैः तस्याः ताम् आनन्दितवान्, तां सन्तोषितवान् इत्यर्थः। अरे एतत् सर्वं तत्र एवमस्ति। एतत् सर्वं दृष्ट्वा किम् अभवत् इत्युक्ते देवशर्मापि तं सर्वं वृत्तान्तम् आलोक्य विस्मितमना इदमाह। अर्थात् एतत् सर्वं दृष्ट्वा, एतत् सर्वं वृत्तान्तं दृष्ट्वा सः बहु आश्चर्येण विस्मितमनाः, सर्वमपि नितरां विस्मितः अभवत्। सः एतत् नितरां विस्मितः भूत्वा सः एतद् उक्तवान्, तत्र शम्बरस्य च या माया नमुचेरपि बले कुभीनसश्चैव सर्वास्ता योषितो विदुः इति। अर्थात् तत्र येषां पुरातनकथाः भवन्ति, ते मायया भिन्नं भिन्नं कार्यं कृतवन्तः। शम्बरासुरः, नमुचि राक्षसः, बलिचक्रवर्ती, लवणासुरस्य माता कुम्भीनसी इत्यादि एते सर्वे बहु मायां दर्शितवन्तः। तर्हि एषः वदति एतेषां माया तु किमपि नास्ति। शम्बरस्य च माया, या माया नमुचेरपि बलेः कुबीनसेः चैव सर्वाः मायाः ताः योषितः विदुः। एताः स्त्रियः सर्वाः मायाः जानन्ति, सर्वविध मायाः एताः महिलाः जानन्ति इति। ताः सर्वाः मायाः स्त्रियः जानन्ति इति देवशर्मा तत्र वदति। किं वदति? हसन्तं प्रहसन्त्येता, रुदन्तं प्ररुदन्त्यपि, अप्रियं प्रियवाक्यैश्च गृह्णन्ति कालयोगतः इति वदति। तत्सर्वं पुनः इतः अग्रिम 5 श्लोकाः सन्ति। ते श्लोकाः वस्तुतः एवं यदा स्त्रियः कथं भवन्ति इति देवशर्मणः दृष्टिविशेषः। तत्र सामान्यतः सर्वश्लोकाः एतादृशाः अपि भवन्ति। स्त्रीणां चटुलतां तत्र प्रतिपादयति इति कृत्वा तत्र केवलम् एकवारं पठित्वा अहम् अग्रे गच्छामि। मम छात्राः अपि स्त्रियः अधिकाः सन्ति इति कृत्वा एतस्य विवरणं कर्तुम् अहम् अधिकं प्रयत्नं न करिष्यामि। तर्हि एतत् सर्वं सन्दर्भानुसारं देवशर्मणः अनुभवः, देवशर्मणः चिन्तितं कार्यमेतत् इति कृत्वा नादिप्रसङ्गप्रमदासु कार्यो न उच्चेदलं स्त्रीषु विवर्धमानम् अतिप्रसक्तैः पुरुषैर्यतस्ता क्रीडन्ति। तत्र क्रीडन्ति किमस्ति? क्रीडन्ति काकैरिव लूनपक्षैः इति एकमस्ति। अर्थात् तत्र एवमस्ति, स्त्रीभिः सह अधिकः स्नेहानुबन्धः न करणीयः। तासां बलं यदि वर्धमानमस्ति, स्त्रीषु विवर्धमानं न उच्येत्। अर्थात् वर्धमानमस्ति तर्हि तदपि न उपेक्षणीयम्। अतिप्रसक्तैः पुरुषैर्यतस्ता, अर्थात् यदि पुरुषाः ताभिः सह अधिकं व्यवहरन्ति, लूनपक्षैः काकैरिह क्रीडन्ति,
यदा लूनपक्षैः काकानां पक्षः यदि लूनाः भवन्ति, कर्तिताः भवन्ति, तर्हि ते दूरं न गन्तुं शक्नुवन्ति। एवमेवं पुरुषान् एताः महिलाः दूरं गन्तुं न अनुमन्यन्ते इति एक उपलक्षणरूपेण एकं श्लोकम् उक्त्वा अग्रे गच्छामि। एतान् श्लोकान् भवन्तः अनन्तरं पश्यन्तु। बहु श्लोकाः सन्ति विषये, तेन कारणेन अहम् एतत् किञ्चित् स्किप् करोमि। एवम् एतत् सर्वं यदा एवमस्ति, एतत् सर्वं पूर्णरूपेण तत्र यदा स्त्रियः एवं भवन्ति, स्त्रियः तादृशं भवन्ति, स्त्रियः एवं भवन्ति इति विवरणमस्ति। तेन तत् इदानीम् अग्रे गच्छामि। एवम् इतः अहं पुनः आरम्भं करोमि। एवं चिन्तयतः, अरे एतत् सर्वम् एवं चिन्तयतः तस्य परिव्राजकस्य सा निशा महता कष्टेन, यदा महता कृच्छ्रेण सा एवं परिव्राजकस्य सा निशा महता कृच्छ्रेण अतिचक्राम। अर्थात् तद् एवं तस्य रात्रि एवमेव महता कष्टेन स रात्रिं यापितवान्। सा च दूतिका छिन्ननासिका, इदानीं नापितायाः कथा। सा च दूतिका छिन्ननासिका स्वगृहं गत्वा चिन्तयामास। अरे इदानीं दूतिकायाः नासिका तु गता अस्ति, सा स्वगृहं प्राप्तवती। इदानीं सा तत्र तस्याः गृहं गत्वा चिन्तयामास, किम् इदानीं कर्तव्यं, कथमेतत् महत् छिद्रं स्थगयितव्यम्। अरे इदानीं किं करणीयं मया, मम मम कथमेतत् महत् छिद्रम्, इदानीं मम महान् व्रणः जातः, तत् कथम् मया स्थगयितव्यम् इति सा चिन्तितवती। अथ तस्मिन् काले तस्याः एवं विचिन्तयन्त्या भर्ता कार्यवशात् राजकुले पर्युषितः। अर्थात् एवमेवं सा यदा तत्र एवमस्ति, तत्र एवं तस्याः तस्मिन्नेव काले सः तत्रैव पर्युषितः आसीत्। रात्रौ किमपि कार्यवशात् राजकुले पर्युषितः तस्याः पतिः। ततः प्रत्यूषे प्रातःकाले उषःकाले स्वगृहम् अभ्युपेत्य द्वारदेशस्थः किम् उक्तवान्, सः द्वारदेशम् गृहस्य द्वारपर्यन्तम् आगत्य सः विविधपौरकृत्योत्सुकतया तामाह। सः क्षुरकः, नापितः, तेन तत् सर्वं तस्य वस्तूनि भाण्डं स्वीकृत्य क्षौरकार्यार्थं गन्तव्यमस्ति, पौरकार्यार्थं गन्तव्यमस्ति। तेन विविध पौरकृत्य उत्सुकतया तामाह। पौरकृत्यानि करणीयानि, पौरकृत्यानि केशकर्तनादि कार्याणि करणीयानि पौराणां, तदर्थम् उत्सुकतया तामाह। भद्रे शीघ्रमानीयतां क्षुरभाण्डम् इति, शीघ्रमानीयतां क्षुरभाण्डं येन क्षौरकर्मकरणाय गच्छामि। अरे भवती शीघ्रं गत्वा मम क्षुरभाण्डम् आनयतु, येन क्षौरकर्मकरणाय गच्छामि। इदानीम् अहं शीघ्रं तत्र गच्छामि इति। सापि छिन्ननासिका प्रत्युत्पन्नमतिः गृहम् अध्यवस्थितैव, अर्थात् क्षुरभाण्डात् क्षुरमेकं समाकृत्य तस्य अभिमुखं प्रेषयामास। सा बुद्धिमती, सा किं कृतवती, छिन्ननासिका अस्ति, प्रत्युत्पन्नमति गृहमध्यस्थितैव, गृहस्य अन्तः एव स्थित्वा कार्यकरणापेक्षया तद् आनीय तस्य हस्ते क्षुरभाण्डात् क्षुरम् एकं, तद् क्षुरं भवति खलु क्षौरस्य तद् छुरिका, तदेकं स्वीकृत्य क्षुरमेकं समाकृष्य ततः निष्कास्य तस्य अभिमुखं प्रेषयामास। तस्य अभिमुखं प्रेषितवती, क्षिप्तवती एषा एकं क्षुरं स्वीकृत्य। नापितः अपि अत्युत्सुकतया तमेकं क्षुरम् अवलोक्य कोपाविष्टः संस्तवन् तं कोपाविष्टः किं कृतवती सा, नापिता तमेकं क्षुरम् अवलोक्य कोपाविष्टः संस्तत अभिमुखमेव तं क्षुरं प्राहिणोत् इति। तर्हि एषा किं कृतवती, अतः सः किं कृतवान्, एतद् दृष्ट्वा तद् अभिमुखमेव कोपाविष्टः सन्, सः बहु कोपाविष्टः जातः, तस्य कोपः आगतः, तस्य उपरि क्षुरं प्रेषितौ, तर्हि एषः कोपाविष्टः जातः। कोपाविष्टः सन् तद् अभिमुखमेव तत् स्वीकृत्य सः तस्याः उपरि क्षिप्तवान् एषः, तद् अभिमुखमेव तं क्षुरं प्राहिणोत्। एतदेव उत्तम अवसरमिति कृत्वा सा किं कृतवती, एतस्मिन् अन्तरे सा दुष्टा
ऊर्ध्वबाहु विधाय सा बहुरोदनं कर्तुम् आरब्धवती। तस्य सा किं कृतवती, सा दुष्टा ऊर्ध्वबाहु विधाय सा किञ्चित् एवं शरीरम् एवं वक्रीकृत्य ऊर्ध्वबाहु विधाय फुत्कर्तुमना गृहात् तत्र किं कृतवती, तत्र एवमस्ति तस्याः एवमस्ति तत्र वाक्यं पुनः पश्यतु। एतस्मिन् अन्तरे सा दुष्टम् ऊर्ध्वबाहु विधाय फुत्कर्तुमनाः गृहात् निश्चक्राम। किं कृतवती तत्र सा दुष्टा नापिति बाहु ऊर्ध्वं प्रसार्य फुत्कृत्य रोदितुम् इच्छन्ति। अर्थात् वारं वारमेव फुत्कृत्य इति यदा वयं रोदनकाले इति कुर्मः खलु, रोदनेन सह बालकानाम् अधिकं भवति, यदा रोदनस्य मध्ये एवं भवति तदेव फुत्कर्तुमना इति वदति, इति करोति फुत्कर्तुमना इति। तत् कृत्वा सा किं वदति, गृहात् बहिः निर्जगाम निश्चक्राम, गृहात् बहिः निष्क्रजे। एष नापितः किमपि न जानाति। सः अहो पापेन बहिर्गत्वा किं कोलाहलं करोति, अहो पापेन अनेन मम सदाचारवर्तिन्याः पश्यत नासिकाच्छेदः विहितः। वस्तुतः किमपि तत्र न भवति, परन्तु पूर्वं स एवं वदति, बहिर्गत्वा वदति, पश्यतु अनेन मम सदाचारवर्तिन्याः, अहं तु सदाचारेण जीवनं करोमि, सदाचारजीवनं करोमि, मम किं कृतवती, पतिव्रतायाः मम नासिकाच्छेदनं कृतवान् अस्ति इति वदति। तत् परित्रायतां परित्रायताम् इति, मम रक्षणं करोतु, मां रक्षन्तु इति बहिः गत्वा स कोलाहलं करोति। अत्रान्तरे तत्र राजपुरुषाः समभ्येस्य तं नापितं लघुटप्रहारैः जर्जरीकृत्य दृढबन्धनैः बद्धा तया छिन्ननासिकया सह धर्माधिकरणस्थानं नीत्वा सभ्यान् ऊचुः। तत्र किमस्ति, अत्रान्तरे एतस्मिन्नेव समये राजपुरुषाः समभ्येत्य, तत्र राजपुरुषाः आगत्य तं नापितं लघुटप्रहारैः, यदा दण्डेन काष्ठेन सम्यक् प्रहारं कृतवान्, एष नापितः किमपि न कृतवान्, सः तस्य दोषः एव नास्ति। लघुटप्रहारैः जर्जरीकृत्य पञ्चर् कृत्वा जर्जरीकृत्य सम्यक् ताडयित्वा एवं कष्टस्थितिं प्राप्य बहु दृढबन्धनैः यदा उत्तमरज्जुभिः बद्धा तया छिन्ननासिकया सह, सा छिन्ननासिका अस्ति इदानीं, नासिका छिन्ना यस्याः सा छिन्ननासिका, छिन्ननासिकया सह धर्माधिकारणस्थानं नीत्वा सभ्यान् ऊचुः। तत्र गत्वा सभ्याः भवन्ति, तत्र एते विधिनिर्णायकाः, तान् प्रति एते राजपुरुषाः एवम् अवदन्। ते किम् अवदन्, तत्र तस्य दण्डः कः इति वयम् अग्रिमे रविवासरे पश्यामः। इदानीं नापितः छिन्ननासिकया नापित्या सह दण्डाधिकारिणां पुरतः वर्तते। दण्डाधिकारिणः तस्य दण्डः कः भवति नापितस्य इति अग्रिमसप्ताहे तस्य कथा समाप्ता भवति। तदनन्तरं मिथ्याविष्णुकौलिककथा इति कथां वयम् अग्रिमसप्ताहे पुनरारम्भं कुर्मः। तावत्पर्यन्तं वयम् अत्र तिष्ठामः। भवान् म्यूट् अस्ति भो।